येनाक्षरसमाम् नायमधिगम्य महेश्वरात् कृत्स्नम् व्याकरणम् प्रोक्तम् तस्मै पाणिनये नमः येन धौतागिरः पुंसाम् विमलैः शब्दवारिभिः तमश्चाज्ञानजम् भिन्नम् तस्मै पाणिनये नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिम् पाणिनिम् सूत्रकारम् च प्रणतोऽस्मि मुनित्रयम् ओ अथ चतुर्थोऽध्यायः प्रथमः पादः ज्ञाप्रातिपदिकात्

डाबुभाभ्यामन्यतरस्याम् अनुपसर्जनात् टिड्ढाणञ्द्वयसज्दघ्नञ्मात्रच्छयप्ठक्ठञ्कञ्क्वरपः यञश्च प्राचांष्फतद्धितः सर्वत्र लोहितादिकतन्तेभ्यः कौरव्यमाण्डूकाभ्याम् च वयसि प्रथमे द्विगोः अपरिमाणविस्ताजितकम्बल्येभ्यो न तद्धितलुकि काण्डान्तात्क्षेत्रे पुरुषात्प्रमाणेऽन्यतरस्याम् बहुव्रीहेरूधसो ङीष् सङ्ख्याव्ययादेर्ङीप् दामहायनान्ताच्च अन उपधालोपिनोऽन्यतरस्याम् नित्यम् सञ्ज्ञा केवलमामकभागधेयपापापरसमानार्यकृतसुमङ्गलभेषजाच्च रात्रेश्चाजसौ अन्तर्वत्पतिवतोऽर्नुक् पत्युर्नो यज्ञसंयोगे विभाषासपूर्वस्य नित्यं सपत्न्या पूतक्रतोरै च वृषाकप्यग्दिकुसितकुसिदानामुदात्तः मनोरौवा वर्णादनुदात्तात्तोपधात्तो नः अन्यतो ङीष् षिद्गौरादिभ्यश्च जानपदकुण्डगोणस्थलभाज नागकालनीलकुशकामुकबराद्वृत्यमत्रावपना विकार शोणात्प्राचाम् वोतो गुणवचनात् बह्वादिभ्यश्च नित्यं छन्दसे भुवश्च पुंयोगादाख्यायाम् इन्द्रवरुणभवशर्वरुद्रमृडहिमारण्ययवयवनमातुलाचार्याणामानुक् क्रीतात्करणपूर्वात् तादल्पाख्यायाम् बहुव्रीहेश्चान्तोदात्तात् अस्वाङ्गपूर्वपदाद्वा स्वाङ्गाच्चोपसर्जनादसंयोगोपधात् नासिकोदौष्ठजङ्घादन्तकर्णशृङ्गाच्च न क्रोडादिबह्वचः सह नैविद्यमानपूर्वाच्च नखमुखात् सञ्ज्ञायाम् दीर्घजिह्वे छंदसे दिक्पूर्वपदांगे वाह सख्यशिश्वेति भाषायां जाते रस्त्री विषयादयो पधात पाक कर्ण पर्ण पुष्प फल मूल वालोत्तर पदाच्च <coughs> इतो मनुष्य जाते उंगुतः बाह्वंतात् संज्ञायाम् पंगोश्च उरूत्तरपदादौ उपम्ये संहितशफलक्षणवामादेश्च कद्रुकमण्डलवोश्चन्दसे संज्ञायां शांगरवाद्ययोंगीन यंगश्च आवट्याच्च तद्धिताः योनस्तिह अणियोरनार्षयोर्गुरूपोत्तमयोश्यङ्गोत्रे गोत्रावयवात् क्रौड्यादिभ्यश्च दैवयज्ञिशौचिवृक्षिसात्यमुग्रिकाण्ठे विद्धिभ्योऽन्यतरस्याम् समर्थानाम् प्रथमाद्वा प्राग्दीव्यतोऽण् अश्वपत्यादिभ्यश्च दिखायापुतर उत्सादिभ्यो उत्साहभ्यों स्त्री पुसाभ्या स्नयोर्लुगन पत्ये गोत्रेलुगचि यूनिलुक्फिणोर सियां एको गोत्रे गोत्रून्य स्त्रिया बाह्वादिभ्यश्च सुधातुरकम् च गोत्रे कुञ्जादिभ्य छ्फञ् नडादिभ्यः फक् हरितादिभ्यो ञः ञोश्च शरद्वच्छुनकदर्भाद्भृगुवत्साग्रायणेषु द्रोणपर्वतजीवन्तादन्यतरस्याम् अनृष्यानन्तर्ययेऽपिदादिभ्योऽ गर्गादिभ्यो मधुबभ्रवोर्ब्राह्मणकौशिको कपबोधांगिसे वतंडाच्च लुक्याश्वादिभ्य फं भर्गात्रिगर्ते शिवादिभ्योण्धाभ्यो नदी मनुषीभ्यन्ना कांधकृष्णिकुरभ्य मातौरुत संख्या संभद्रापुरवाया कन्याया कनेनचा विकर्णनशुंगच्छगलाद्वत्सभरद्वाजात्रिशो पेलाजावा ढक्चमंडोका स्त्रेभ्यो ढक द्वैचा ह इतश्चानिया ह शोभरिभ्यस्चा विकर्णकुशीतकात काश्यपे भ्रुवो वक्षा कल्याण्यादीना मिनंग कुलटायावा चटकाया ऐरक गोधाया अड्ढक आरगुदीचा क्षुद्राभ्योवा पितृश्वसुष्ठन ढकिलोपा मातृश्वसुष्ठा चतुष्पाद्भ्यो ढाई ग्रिष्ट्यादि क्षत्राद्घः कुलात्खः अपूर्वपदादन्यतरस्य यड्ढकयौ महाकुलादई खयौ दुष्कुलाड्ढक स्वसुच्छः भ्रातरव्यच्च व्यंसपत्नी रेवत्यादिभष्टक गोत्रस्त्रिया कुत्सनेनच वृद्धाठक सौवीरेषु बहुलं ेश्च फाण्टाहृतिमिमताभ्यां न फिञ कुर्वादिभ्योऽण्यः सेनान्तलक्षणकारिभ्यश्च उदीचा ञ् तिकादिभ्यः फिञ् कौशल्यकार्मार्याभ्याम् च अणोद्व्यचः उदीचां वृद्धादगोत्रात् वाकिनादीनाङ्कुक्च पुत्रान्तादन्यतरस्याम् प्राचामवृद्धात्फिन्बहुलम् मनोर्जाता वञ्जतौषुक् च अपत्यं गौत्रप्रभृतिगोत्रम् जीवति तु वंश्येयुवा भ्रातरि च ज्यायसि वान्यस्मिन्सपिण्डे स्थविरतरे जीवति वृद्धस्य च पूजायाम् यूनश्च कुत्सायाम् जनपदशब्दात्क्षत्रियादञ् साल्वेयगान्धारिभ्याम् च द्व्यञ्मगधकलिङ्गसूरमसादण् वृद्धेत्कोसलाजादाङ् कुरुनादिभ्योऽण्यः साल्वावयवप्रत्यग्रथकलकूटात्मकादिञ् ते तद्राजाः कम्बोजाल्लुक् क्रियामवन्ति कुन्ति कुरुभ्यश्च अतश्च न प्राच्यभर्गादियौधेयादिभ्यः ङ्याब्विगोषिद्गौरादिवाहो दैवयज्ञयञोर्द्वेचो महाकुलान्मनोर्जातावष्टादश इति प्रथमः पादः अथ द्वितीयः पादः तेन रक्तं रागात् लाक्षारोचनाशकलकर्दमाठक् नक्षत्रेण युक्तः कालः लुबविशेषे संज्ञायां श्रवणाश्वत्थाभ्यां द्वन्द्वाच्छः दृष्टं सामा मा कलेर्ढक् वामदेवाड्यड्यौ परिवृतो रथः पाण्डुकम्बलादिनिः द्वैपवैयाघ्रादञ कौमारापूर्ववचने तत्रोद्धृतमत्रेभ्यः स्थण्डिलाच्छैतरिव्रते संस्कृतम्भक्षाः शूलोखाद्यत् दध्नष्ठक् उदश्वितोऽन्यतरस्याम् सास्मिन पौर्णमासीति आग्रहायण्यश्वत्थाट्ठक विभाषा फाल्गुनी श्रवणा कार्तिकी चैत्रेभ्यः सास्य देवता कस्येत शुक्राद्घन घन अपो नप्त्रपाम नप्त्रभ्याम घा छचा महेंद्राद घानोचा सोमाट्यन द्यावा द्यावापृथिवीशुनासीरमरुत्वदग्नीषोमवास्तोष्पतिगृहमेधाच्छ च अग्नेऽर्ढक् कालेभ्योऽभवत् महाराजप्रोष्ठपदाठ्णञ् पितृव्यमातुलमातामहपितामहाः तस्य समूहः भिक्षादिभ्यो गोत्रोऽक्षोष्ट्रोरभ्रराजराजन्यराजपुत्रवत्समनुष्याजाद्वञ् केदाराद्यञ् च ठैकवचिनश्च ब्राह्मणमाणववाडवाद्यत् ग्रामजनबन्धुभ्यस्तल् अनुदात्तादेरै खण्डिकादिभ्यश्च चरणेभ्यो धर्मवत् अचित्तः स्तिथेनोष्ठक् केशाश्वाभ्यां यैच्छावन्यतरस्याम् पाशादिभ्यो यः खलगोरथात् इनित्रकट्यचश्च विषयो देशे राजन्यादिभ्यो वुञ्षु भौरिक्याद्यैषु कार्यादिभ्योविधल् सोऽ स्यादिरिति छन्दसः प्रगाथेषु सङ्ग्रामे प्रयोजनयोद्धृभ्यः तदस्याम् प्रहरणमिति क्रीडायाम् णः घञञः सा क्रियेति ञः तदधीते तद्वेदा क्रतूक्थादिसूत्रान्ताटक् क्रमादिभ्यो वुन् अनुब्राह्मणादिनिः वसंतादिभ्यष्ठक प्रोक्तालुक सूत्राच्यकोपधात छंदो ब्राह्मणानि च तद्विषयाणि तदस्मिन्नस्तीति देशे तन्नाम्नि तेन निर्वृत्तं तस्य निवासः अदूरभवश्च ओरै मतोश्च बह्वजङ्गात् बह्वचः कूपेषु उदक्च्च विपाशः सङ्कलादिभ्यश्च स्त्रीषु सौवीरसाल्वप्राक्षु सुवास्त्वादिभ्यो ऽण् रोणी कोपधाच्च वञ्झङ्कठजिलसेनिरढै्यायाफक्फिञयकठकोरीहणकृशाश्वर्ष कुमुदकाशतृणप्रेक्षाश्मसखिसङ्काशबलपक्षकर्णसुतङ्गमप्रगतिन्वराहकुमुदादिभ्यः जनपदेलुप् वरणादिभ्यश्च शर्करायावा ठक्छौ च नद्यां मतुप् मध्वादिभ्यश्च कुमुदनडवेतसेभ्योऽड्मतुप् नडशादाड्वलच् शिकाया वलच उत्करादि भृष्टा नडादीनां कुक्चा शेषे राष्ट्रावारपाराद घकाऊः कत्रियादिभ्यो खयाऊः कत्रियादि भैड़ घकायें कुलकुक्षिग्रीवा कापि श्याष्फक् रङ्कोरमनुष्येण् च द्युप्रागपागुदक्प्रतीचो यत् कन्थायाष्ठक् वर्णौवुक् अव्ययात्यप् ऐषमो ह्यश्वसोऽन्यतरस्याम् उदीच्य प्रस्थोत्तर बह्वचोऽन्तोदात्तात् पधादन्न कण्वादिभ्यो गोत्रे इञश्च न द्व्यचःप्राच्यभरतेषु वृद्धाच्छः भवतष्ठक्षसौ काश्यादिभ्यष्ठञ्जिठौ वाहीकग्रामेभ्यश्च विभाषोशीनरेशो ओर्देशेठञ् वृद्धात् प्राचाम् धन्वयोपधाद्वञ् प्रस्थपुरवहान्ताच्च रोपधेतोः प्राचाम् जनपदतदवध्योश्च अवृद्धादपि बहुवचनविषयात् कच्छाग्निवक्त्रवर्तोत्तरपदात् धूमिभ्य नगरात्कुत्सन प्रावीण्यो मनुष्ये विभाषाकुयुंधराभ्या मद्रवृज्यो कन् कोपधा कच्छादिभ्य मनुष्य अपदातौ अपदाऊ गोयवाग्वोश्च गर्तरपदा छदिभ्य प्राचाकटादे राज्य कच वृद्धादेकाखोपधा कंथाफलदनगरग्राम पदा पर्वताच विभाषाष्येकर्णार्वाजे तेन क्रमादिभ्यो स्मिण्ठञ्क्रमादिभ्यो जनपदेऽद्युप्रागपाग्धन्ववृद्धात्पञ्च इति द्वितीयः पादः अथ तृतीयः पादः युष्मदस्मदोरन्यतरस्याम् खञ् तस्मिन्नणि च युष्माकास्माकौ तव कममममकावेकवचने परावराधमोत्तमपूर्वाच्च दिक्पूर्वपदा्ठञ् च ग्रामजनपदैकदेशादञ्ठञञ मध्यान्मः असाम्प्रतिके द्वीपादनुसमुद्रं यञ् कालाट्ठञ् श्राद्धेशरदः विभाषारोगातपयोः निशाप्रदोषाभ्याञ्च च श्वसस्तुट् च सन्धिवेलादृतुनक्षत्रेभ्यो ण् प्रावृष एण्यः वर्षाभ्यष्ठक् छन्दसिठञ् वसन्ताच्च हेमन्ताच्च सर्वत्राञ्चतलोपश्च सायञ्चिरम् प्राह्णेप्रगेव्ययेभ्यष्ट्युट्युलौ तृट् च विभाषापूर्वाह्णापराह्णाभ्याम् तत्र जातः प्रावृषष्ठप् सञ्ज्ञायाम् शरदो वुञ् पूर्वाह्णापराह्णार्द्रामूलप्रदोषावस्कराद्वन् पथः पन्थ च अमावास्यायावा वा अच सिन्ध्वपकराभ्याम् कन् अणयौ च श्रविष्ठा फल्गुन्यनुराधा स्वातिष्य पुनर्वसु हस्तविशाखा षाढा बहुलाल्लुक् स्थानान्तगोशालखरशालाच्च वत्सशालाभिजिदश्वयुक्षतभिषजो वा नक्षत्रेभ्यो बहुलं कृतलब्धक्रीतकुशलाः प्रायभवः उपजानूपकर्णोपनिवेष्ठक् सम्भूते कोषाढञ् कालात्साधुपुष्प्यत्पच्यमानेषु उक्ते च आश्वयुज्या ग्रीष्मवसन्तादन्यतरस्याम् देयमृणे कलाप्यश्वत्थयवबुसाद्वुन् ग्रीष्मावरसमाद्वञ् संवत्सराग्रहायणीभ्याम् ठञ्ज व्याहरति मृगः तदस्य सोढं तत्र भवः दिगादिभ्यो यत् शरीरावयवाच्च दृतिकुक्षिकलशिवस्त्यस्त्यहेर्ढञ् ग्रीवाभ्योऽच्च गम्भीराञ्यः अव्ययीभावाच्च अन्तःपूर्वपदाञ् ग्रामात्पर्यनुपूर्वात् जिह्वामूलाङ्गुलेच्छः वर्गान्ताच्च अशब्दे यत्खावन्यतरस्याम् कनलङ्कारे तस्य व्याख्यान इति चौ व्याख्यातव्यनाम्नः बह्वचोऽन्तोदात्ताढ्ठञ् क्रतुयज्ञेभ्यश्च अध्यायेष्वेवर्षेः पौरोडाशपुरोडाशात्ष्ठन् पौरो छन्दसो यदणौ द्व्यजृद्ब्राह्मणर्प्रथमाध्वरपुरश्चरणनामाख्याताठक् अणृगयनादिभ्यः तत आगतः ठगायस्थानेभ्यः शुण्डिकादिभ्यो ऽण् विद्यायोनिसम्बन्धेभ्यो वुञ् ऋतष्ठञ् पितुर्यच्च गोत्रादङ्कवत् हेतो मनुष्येभ्यो न्यतरस्यं रूप्यः मयट्चा प्रभवते विदूरान्यः तद्गच्छति पथिदूतयः अभिनिष्क्रामति द्वारं अधिकृत्य कृते ग्रंथे श्रीशुक्रन्दयम सभद्वन्वेन्द्रजननादिभ्यश्चः सोस्य निवासः अभिजनश्च आयुधजीविभ्यच्छः पर्वते षण्डिकादिभ्योऽञ्यः सिन्धुतक्षशिलादिभ्यो णञञ तूदीशलातुरवर्मतीकूचवाराढ्ढक्छण्ढञ्जकः भक्तिः अचित्ताददेशकालाड्ठक् महाराजाड्ठञ् वासुदेवार्जुनाभ्यां वन् गोत्रक्षत्रियाख्येभ्यो बहुलम् वञ् जनपदिनाम् जनपदवत्सर्वम् जनपदेन समानशब्दानाम् बहुवचने तेन प्रोक्तं तित्तिरिवरतम् तु खण्डिको खाच्छण् काश्यपकौशिकाभ्यामृषिभ्याम् कलापि वैषम्पायनान्ते वासिभ्यश्च पुराण प्रोक्ते शुब्र ब्राह्मण कल्पेशौ कठचरकालुक आदिभ्यश्चन्दसे कलापिनोण छगलिनो ढ़िनुक पाराशरिय शिलालिभ्यां भिक्षुणट सूत्रयोः कर्मन्द कृषाश्वादिनिह तेनैकदिक उरसो यच्चा उपज्ञाते क्रते ग्रंथे संज्ञाया कुलालाभ्यो वु क्षुद्रभ्रमरवर पद पद तेदम रहात पत्रपूर्वाद पत्र्भ्युपरषदीराट्ठक द्वंदवादर मैथुनिकोर गोत्रचरणाद्वञ् सङ्घाङ्कलक्षणेष्वञ्ञामण् शाकलाद्वा छन्दो गौक्थिकयाज्ञिकबह्वृचनटाञ्यः न दण्डमाणवान्तेवासिषु रैवतिकादिभ्यश्चः कौपिञ्जलहास्तिपदादण् आथर्वणिकस्येकलोपश्च तस्य विकारः अवयव प्राण्योषधिवृक्षेभ्य बिल्वादिभ्यो कोपधाचुजतुनो शुक ओर अदात्ता पलाशादिभ्यो वह शम्याश्ल मयड्वतर्भाषायाम्याादनोर निधशरादिभ्य गोश्च पुरीषे पिष्टाच्च संज्ञायाम् कन् व्रीहेः पुरोडाशे असञ्ज्ञायाम् तिलयवाभ्याम् द्व्यच्छन्दसि नो त्वद्वर्धबिल्वात् तालादिभ्यो ऽण् जातरूपेभ्यः परिमाणे प्राणिरजतादिभ्योऽ निता चतत प्रत्ययात् कृतवत् परिमाणात् उष्ट्रा द्वय उमोर्णयोर्वा एण्याढय गोपयसोर्यते द्रोष्टा मानेवयः फलेलुक् प्लक्षादिभ्योण जम्बवा लुपचा कंसीयपरशव्ययोर्यञ्यौ लुक्चा युष्मद्धेमन्ता सम्भूते ग्रामाद्धेतुतेन रथात्पलाशादिभ्योऽ द्रोश्चाष्टौ इति तृतीयः पादः अथ चतुर्थः पादः प्राग्वहतेष्ठक् तेन दीव्यति खनति जयति जितम् संस्कृतम् कुलत्थकोपधादण् तरति गोपुच्छाट्ठञ् नौद्विचष्ठन् चरति आकर्षात्ष्ठल् पर्पादिभ्यष्ठन् श्वगणाट्ठञच वेतनादिभ्यो जीवति वस्नक्रयविक्रयाट्ठन् आयुधाच्छ च हरत्युत्सङ्गादिभ्यः भस्त्रादिभ्यष्ठन् विभाषाविवधात् अण्कुटिलिकायाः निर्वृत्ते क्षद्यूतादिभ्यः क्त्रेर्मम् नित्यम् अपमित्ययाचिताभ्यां कक्कनौ संसृष्टे चूर्णादिनिः लवणाल्लुक् मुद्गादन् व्यञ्जनैरुपसिक्ते ओजः सहोम्भसावर्तते तत्प्रत्यनुपूर्वमीपलोमकूलं परिमुखञ्च प्रयच्छति गर्ह्यं कुसीददशैकादशात्ष्ठन्ष्ठचौ पुञ्छति रक्षति शब्ददर्दुरं करोति पक्षिमत्स्यमृगान्हन्ति परिपन्थञ्च तिष्ठति माथोत्तर तरा पदा पदव्यनुपदंधावति आक्रंदा ठिञ्चा पदोत्तर तरा पदंग्रंधाति प्रतिकंठार थलला मन्चा धर्मम् चरति प्रतिपाथमेति ठम्स्चा समावायान समावैति संज्ञायां ललाटकुक्कुट्यौ पश्यति तस्य धर्म्यम् अण्महिष्यादिभ्यः ऋतोञ् अवक्रयः तदस्य पण्यं लवणाठ्ठञ् किसरादिभ्यष्ठन् शलालुनोऽन्यतरस्यां शिल्पं मड्डुकझर्झरादनन्यतरस्याम् हरणम् परश्वधा शक्त्यष्ट्योरीकक् अस्तिनास्तिदिष्टं मतिः शीलम् छत्रादिभ्यो णः कर्माध्ययने वृत्तम् बह्वच्पूर्वपदाञ् हितम् भक्षाः तदस्मै दीयते नियुक्तम् श्राणामांसौदनाट्टिठन् भक्तादनन्यतरस्याम् तत्र नियुक्तः अगारान्ताट्ठन् अध्यायिन्यदेशकालात् कठिनान्तप्रस्तारसंस्थानेषु व्यवहरति निकटे वसति आवसथात्ष्ठल् प्राघिताद्यत् तद्वहति रथयुगप्रासंगम धुरो यड्ढकौ ख सर्वधुरात एकधुरा दुख्च शकटादन्न हलसीरा ठक संज्ञायाम जन्याह विद्यत्य धनुषा धनगणं लब्धा अन्नाण्णह वशंगतह मूलमस्या मूलमस्याबर्हि सञ्ज्ञायाम् धेनुष्या गृहपतिना संयुक्तेऽन्यः नौ वयो धर्मविषमूलमूलसीतातुलाभ्यस्तार्यतुल्यप्राप्यवध्या नाम्यसमसमितसंमितेषु धर्मपत्यर्थन्यायादनपेते छन्दसो निर्मिते उरसोञ्च हृदयस्य प्रियः बन्धने चर्षौ मतजनहलात्करणजल्पकर्षेषु तत्र साधुः प्रतिजनादिभ्यः खञ् भक्ताण्णः परिषदोऽण्यः कथादिभ्यष्ठक् गुडादिभ्यष्ठञ् पत्यतिथिवसतिस्वपतेर्ढञ् सभायायः धन्दसि समानतीर्थेवासी समानोदरेशैत ओचोदात्तः सोदराद्यः भवेच्छन्दसि पाथोनदीभ्याम् ड्यण् वेशन्तहिमवद्भ्यामण् स्रोतसो विभाषाड्यड्यौ सगर्भसयूथसनुताद्यन् तुग्राद्घन् अग्राद्यते घच्छौच समुद्राभ्राद्घ बर्षि दत्त दूत भागकर्मण रक्षो या नाम हननी रेवती जगती हविष्याभ्य प्रशस्े असुर से स्व मयामण तद्वा नासा मुपधानो मंत्रु लुक्च अश्विमानन वयस्यासुमूर्ध मतुप मत्वर्थे मासतन्वो मधोर्न्यच ओजसोहनियत्खौ वेशो यश आदेर भगाद्यल खच पूर्वैह कृतमिन यौच अद्भिस्संस्कृतं सहस्रेन सम्मितौग्ह मतौच सोममर्हति यः मये च मधोः वसोः समूहे च नक्षत्राद्घः सर्वदेवात्तातिल् शिवशमरिष्टस्य करे भावे च प्राग्वहतेरपमित्यधर्मशीलहलपरिषदो रक्षो नक्षत्राच्चत्वारि इति चतुर्थः पादः इति चतुर्थोऽध्यायः